श्रीनवग्रहकवचं ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां
रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु
नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता
काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः। ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रौ लभते पुत्रं
धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राह शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुअपत्या जीववस्सा कवचस्य प्रसादतः श्रीग्रहयामले उत्तरखण्डे नवग्रह कवचं नवग्रहादिदेवार्पणमस्तु।